Please recite your name and birth star. यजमानस्य सर्वाभीष्टसिद्ध्यर्थे अर्चनं करिष्ये। ॐ स्कन्दाय नमः। ॐ कुमाराय नमः। ॐ सेनान्ये नमः। ॐ अग्निजन्मने नमः। ॐ विशाखाय नमः। ॐ शङ्करात्मजाय नमः। ॐ शिवस्वामिने नमः। ॐ गणस्वामिने नमः। ॐ सर्वस्वामिने नमः। ॐ सनातनाय नमः। ॐ अनन्तशक्तये नमः। ॐ अक्षोभ्याय नमः। ॐ पार्वतीप्रियनन्दनाय नमः। ॐ गङ्गासुताय नमः। ॐ शरोद्भूताय नमः। नानाविध परिमळ पत्र पुष्पाञ्जलिं समर्पयामि। अघनाशनोऽयं धूपः। ज्ञानप्रदोऽयं दीपः। अमृतोपकारं निवेदयामि। अथ कर्पूरज्योतिः।